दशकम्पत् ए आनन्दरूप भगवन्नयि देवतारे प्राप्ते प्रदीप्तभवदङ्गनिरीयमाणैः कान्दिव्रजैरिव खना विरुचे किलवर्षवेला आशासु शीतलतरासु पयोदतो यैराशासिताप्तिविवशेषु च सज्जनेषु नैषागरोदयविधौ निशिमध्यमायाम् क्लेशाबहस्त्रिजगदां त्वमिहा विरासि सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दगोविन्द हरे नारायणा हरे നരണ നാരായണ ഹരേ നാരായണ ഹരേ നാരായണ ഹരേ നാരായണ ഹരേ നാര लि स्पृशा विवभुषा दथुषा विभूदीरुद्यत्किरीडकडगाङ्गदहारभासा शङ्खारिवारि जगदा परिभासितेन मेखासितेन परिलेसिध वक्षस्थली सुखनिलीन विलासि लक्ष्मी सुखनिलीनविलासिलक्ष्मी मन्दाक्षलक्षितकडाक्षविमोक्षभेदैः तन्मन्दिरस्य खलगं सुदेवा शरिस्तुधीरमुनिमण्डलचेदसोऽपि दूरस्थितं बबुरुदीक्ष्य निजे क्षणाभ्याम् आनन्दबाष्पपुलगोद्गमगद्गदार्द्रस्तुष्टा दृष्टिमगरन्दरसं भवन्दम् देव प्रसीदपरपूरुषतापवल्ली निर्लूनिदात्र समनेत्र कलाविलासिन् खेदानपाकुरु कृपा ैरित्यादितेन मुदितेन चिरं नुतो भूः मात्रा च नेत्रसलिलास्तृदगात्रवल्या स्तोत्रैरभिष्टुदगुणकरुणालयस्त्वं प्राचीन प्रतिबोध्यताभ्याम् मा दुर्गिरादथिथ मानुषबालवेशम् त्वत्प्रेरितस्तदनु नन्दतनूजया व्यत्यासमारचयितुम् स हिशूरसूनुः त्वां हस्तयोरहृतचित्तविधार्यमार्यैरम्भोरुहस्तकलहंस किशोरम्यम् जादा तदा पशुपसत्मनि योगनिद्रा निद्राविमुद्रितमथाकृतपौरलोकम् त्वत्प्रेरणात् किमिह चित्रमचेदनैर्यद् द्वारैस्वयं व्यखडि सङ्घटितै सुगाठम् सर्वत्र गोविन्दनाम गोविंद गोविन्दगोविन्दा अम्मे नारायणा देवः यण शेषेण भूरिपणवारिद वारिनाथ स्वैरं प्रदर्शितपथो मणिदीपितेन त्वां धारयन् स खलु धन्यतमप्रदस्थे सोऽयं मम नाशय रोगवे सर्वत्र सर्वत्र गोविन्दनाम सङ्गीर्तनं गोविन्दगोविन्दा गो